राजो उवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा तथाइनः शत्रून् येन गुप्तो जयन् मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाश्रु महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनाः शृणुः। विश्वरूप उवाच धौताङ्ग्रिपाणिराचस्य सपवित्र उदङ्मुखः कृतस्त्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम संह्योदभय आगते पादयोर्जानुनोरुर्वोरुदरे हृद्यथोरसि मुखे शिरस्यानुपुर्व्यादोङ्कारादीनि विन्यसे। ॐ नमो नारायणायेति विपर्यमथापि वा करन्यासं ततः कुर्याद्वादशाक्षरविद्यया प्रणवादीयकारान्तमङ्गुल्यङ्गुष्ठपर्वसु न्यसेद् हृदय ओङ्कारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये णकारं शिखया न्यसेत् वेकारं नेत्रयोर्युञ्ज्यान्यकारं सर्वसन्धिषु मकारमश्रमुद्दिश्य मन्त्रमूर्ति भवेद् बुधः सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इत्यात्मानं परं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्या तेजस्तपो मूर्तिम् इमं मन्त्रमुदाहरेत्। ॐ हरिर्विद्यान्मम सर्वरक्षान्यस्ताङ्घ्रिपद्मः पतङ्गेन्द्रपृष्ठे दरारिचर्मासि गदेषु चाप पाशान्दधानोऽष्टगुणोऽष्टबाहुः जलेषु मां रक्षति मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायाबटुवामनुव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिप्रभुः पाया नृसिंहो सुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेतुर्यपतंशगर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वन्दष्ट्रयोन्निद्धतरो वराहः रामोद्रिकूटेष्वथ विप्रवासे स लक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगाद्दथ योगनाथः पायाद्गुणेश कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवाद्धयाननु मां पथि देवहेलनात् देवर्षिर्वयः पुरुषार्चनान्तरात् कुरुमो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृशभो निर्जितात्मा यज्ञश्च लोकाद्वताज्जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुधस्तु पाखण्डगणात् प्रमादात् कल्किः कलेह कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्द असङ्गवमात्तवेणुः नारायणः प्राहन उदात्त शक्तिः मध्यं दिने विष्णुहरीन्द्रपाणिः देवोपराह्न मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोवतु पद्मनाभः
श्रीवत्स धामा पररात्र ईशः प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरि सैन्यमाशु कक्षं यथावात सखोहुताशः गदेश निस्पर्शन विस्फुलिंगे निष्पिण्ड निष्पिण्ड्यजित प्रियासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहोश्चूर्णय चूर्णयारीन् त्वं यातु धान् प्रथम प्रेतमात्रि पिशाच विप्रग्रह घोरदृष्टीन् नरेन्द्र विद्रावय कृष्ण पूरितो भीमस्वनूरेर्हृदयानि कंपयन् त्वं तिक्मधारासिवरारि सैन्यम् ईश प्रयुक्तो मम छिन्धि छिन्धि चक्षुंश चरमन् शतचन्द्रछादय द्विषामघूनां हर पाप चक्षुषां यन्नो भयं ग्रहेभ्यो भूत केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्टृभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवन् नामरूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्र स्तोमच्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनस्य वाहनम् सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षो दिक्षूर्ध्वमधः समन्तादन्तबहिर्भगवान्नारसिंहः प्रहापयं लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विदेश्यस्यञ्जसा येन दंशितो सुरयूथपान् एतद्वारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात्स विमुच्यते न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याध्यादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ स मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत् सद्यः स विमानो ह्यवाक्षिराः स बालखिल्यवचनादः थीन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच यम् इदं शृणुयात्काले
यो धारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यति सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाक्षतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्। इति श्रीमद्भागवते षष्ठस्कन्धे अष्टमे अध्याये नारायणकवचम् सम्पूर्णम्।